ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अर्चितानाम् अमूर्तानाम् पितॄणाम् दीप्ततेजसाम् नमस्यामि सदा तेषाम् ध्यानिनाम् दिव्यचक्षुषाम्। इन्द्रादीनाम् च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणाम् तथान्येषाम् तान् नमस्यामि कामदान्। मन्वादीनाम् च नेतारो सूर्यचन्द्रमसोस्तथा तान् नमस्याम्यहम् सर्वान् पितॄन्यप्युपधावपि। नक्षत्राणाम् ग्रहाणाम् च वायुवग्न्योर्नभसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणाम् जनितृंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्योऽहम् कृताञ्जलिः। प्राजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यः तथा लोकेषु सप्तसु स्वायम्भुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगिमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगताम् अहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄन् अहम्। अग्निसोममयम् विश्वम् यतयेतद् अशेषतः। ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्यो अखिलेभ्यो योगिभ्यो पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदंस्तु स्वधा भुजः।